ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः
श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी आमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैषट्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी
सदृशी आमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैः षट्चरणताम्